ओम श्री महालक्ष्मी नमः। श्री सूक्तम्। ओम हिरण्यवर्णां हरिणीं सुवर्णरजत्सज्रां चंद्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानः अश्वपूर्वां रथमद्यां हस्तिनादमोदिनीं श्रियं देवीमुपेवये श्रीमादेवी जुष्यतां कांसोऽस्मितां हिरण्यप्रकारा माद्राज्वलन्ती तृप्ता तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवये श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदरां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्णे नशतां तां वर्णे आदित्यवर्णे तपसो अधिजातो वनस्पतिस्तवक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु यान्तराश्य बाह्यलक्ष्मीः उपैतु मा देवशकः कीर्तिश्च मणिना सह प्रादुर्भूतो अस्मि राष्ट्रेऽस्मिन् कीर्तिमद्भि ददातु मे क्षुप्तिपाशामलां ज्येष्ठां लक्ष्मीं नाश्यमाम्यहम् अभूतिं समृद्धिं च सर्वां निरुदे मे गृहात् कन्दद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रियं यशतां यश कर्दमेन प्रजाभूता मयि सम्भव कर्दमं श्रियं वासनं मे कूले मातरं पद्ममालिनीम् आपसज्जन्तु सिद्धानि चिक्लितवस मे गृहे नीचदेवीं मातरं श्रियं वासनं मे कुले आर्द्रां पुष्पकर्णीं पुष्टिं पिङ्गला पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह आर्द्राय कर्णीं व्यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान् विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुह्यदाज्यमन्वः सुप्तं पंचदर्शं च श्रीकाम सततं जपेत्। ओम श्री महालक्ष्मी नमः। श्री सूक्तम्। ओम हिरण्यवर्णां हरिणीं सुवर्णरजत्सज्रां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानः अश्वपूर्वां रथमद्यां हस्तिनादमोदिनीं श्रियं देवीमुपेवये श्रीमादेवी जुष्यतां कांसोऽस्मितां हिरण्यप्रकारा माद्राज्वलन्ती तृप्ता तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवये श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदरां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्णे नशतां तां वर्णे आदित्यवर्णे तपसो अधिजातो वनस्पतिस्तवक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु यान्तराश्य बाह्यलक्ष्मीः उपैतु मा देवशकः कीर्तिश्च मणिना सह प्रादुर्भूतो अस्मि राष्ट्रेऽस्मिन् कीर्तिमद्भि ददातु मे क्षुप्तिपाशामलां ज्येष्ठां लक्ष्मीं नाश्यमाम्यहम् अभूतिं समृद्धिं च सर्वां निरुदे मे गृहात् कन्दद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रियं यशतां यश कर्दमेन प्रजाभूता मयि सम्भव कर्दमं श्रियं वासनं मे कूले मातरं पद्ममालिनीम् आपसज्जन्तु सिद्धानि चिक्लितवस मे गृहे नीचदेवीं मातरं श्रियं वासनं मे कुले आर्द्रां पुष्पकर्णीं पुष्टिं पिङ्गला पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह आर्द्राय कर्णीं व्यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयीं लक्ष्मीं जातवेदो आवह
ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योस्वान् विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुह्यदाज्यमन्वः सुक्तं पंचदर्शं च श्रीकाम सततं जपेत्। ओम श्री महालक्ष्मी नमः। श्री सूक्तम्। ओम हिरण्यवर्णं हरिणीं सुवर्णरजतसज्रां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानः अश्वपूर्वां रथमद्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपेवये सीमादेवी जुष्यतां कांसोऽस्मितां हिरण्यप्रकारा माद्राज्वलन्ती तृप्ता तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवये श्रियां चन्द्रां प्रभासां निशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदरां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्णे नशतां तां वर्णे आदित्यवर्णे तपसो अधिजातो वनस्पतिस्तवक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु यान्तराश्य बाह्यलक्ष्मीः उपैतु मा देवशतः कीर्तिश्च मणिना सह प्रादुर्भूतो अस्मि राष्ट्रेऽस्मिन् कीर्तिमद्भि ददातु मे क्षुप्तिपाशामलां ज्येष्ठां लक्ष्मीं नाश्यमाम्यहम् अभूतिं समृद्धिं च सर्वां निरुदे मे गृहात् कंदद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रियं यशतां यश कर्दमेन प्रजाभूता मयि संभव कर्दमं श्रियं वासनं मे कूले मातरं पद्ममालिनीं आपसज्जन्तु सिद्धानि चिक्लितवस मे गृहे नीचदेवीं मातरं श्रियं वासनं मे कुले आर्द्रां पुष्पकर्णीं पुष्टिं पिङ्गला पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह आर्द्राय कर्णीं व्यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योस्वान् विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुह्यदाज्यमन्वः सुक्तं पंचदर्शं च श्रीकाम सततं जपेत्। ओम श्री महालक्ष्मी नमः। श्री सूक्तम्। ओम हिरण्यवर्णं हरिणीं सुवर्णरजतसज्रां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानः अश्वपूर्वां रथमद्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपेवये सीमादेवी जुष्यतां कांसोऽस्मितां हिरण्यप्रकारा माद्राज्वलन्ती तृप्ता तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवये श्रियां चन्द्रां प्रभासां निशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदरां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्णे नशतां तां वर्णे आदित्यवर्णे तपसो अधिजातो वनस्पतिस्तवक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु यान्तराश्य बाह्यलक्ष्मीः उपैतु मा देवशतः कीर्तिश्च मणिना सह प्रादुर्भूतो अस्मि राष्ट्रेऽस्मिन् कीर्तिमद्भि ददातु मे क्षुप्तिपाशामलां ज्येष्ठां लक्ष्मीं नाश्यमाम्यहम् अभूतिं समृद्धिं च सर्वां निरुदे मे गृहात् कंदद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रियं यशतां यश कर्दमेन प्रजाभूता मयि संभव कर्दमं श्रियं वासनं मे कूले मातरं पद्ममालिनीं आपसज्जन्तु सिद्धानि चिक्लितवस मे गृहे नीचदेवीं मातरं श्रियं वासनं मे कुले आर्द्रां पुष्पकर्णीं
पुष्टिं पिंगला पद्ममालिनीं चंद्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह आद्राय करणीं व्यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योस्वान विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुह्य दाज्यमन्वः सुक्तं पंचदर्शं च श्रीकाम सततं जपेत्। ओम श्री महालक्ष्मी नमः। श्री सूक्तम्। ओम हिरण्यवर्णां हरिणीं सुवर्णरजतसज्रां चंद्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानः अश्वपूर्वामृतमद्यां हस्तिनादमोदिनीं श्रियं देवीमुपेवये श्रीमादेवी जुष्यतां कांसोस्मितां हिरण्यप्रकारा माद्राज्वलन्ती तृप्ता तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवये श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदरां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्णे नशतां तां वर्णे आदित्यवर्णे तपसो अधिजातो वनस्पतिस्तवक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु यान्तराश्य बाह्यलक्ष्मीः उपैतु मा देवशतः कीर्तिश्च मणिना सह प्रादुर्भूतो अस्मि राष्ट्रेऽस्मिन् कीर्तिमद्भि ददातु मे क्षुप्तिपाशामलां ज्येष्ठां लक्ष्मीं नाश्यमाम्यहम् अभूतिं समृद्धिं च सर्वां नेणुदे मे गृहात् कंदद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रियं यशतां यश कर्दमेन प्रजाभूता मयि संभव कर्दमं श्रियं वासनं मे कूले मातरं पद्ममालिनीं आपसज्जन्तु सिद्धानि चिक्लितवस मे गृहे नीचदेवीं मातरं श्रियं वासनं मे कुले आद्रां पुष्पकर्णीं पुष्टिं पिंगला पद्ममालिनीं चंद्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह आद्राय करणीं व्यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योस्वान विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुह्य दाज्यमन्वः सुक्तं पंचदर्शं च श्रीकाम सततं जपेत्। ओम श्री महालक्ष्मी नमः। श्री सूक्तम्। ओम हिरण्यवर्णां हरिणीं सुवर्णरजतसज्रां चंद्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानः अश्वपूर्वामृतमद्यां हस्तिनादमोदिनीं श्रियं देवीमुपेवये श्रीमादेवी जुष्यतां कांसोस्मितां हिरण्यप्रकारा माद्राज्वलन्ती तृप्ता तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवये श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदरां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्णे नशतां तां वर्णे आदित्यवर्णे तपसो अधिजातो वनस्पतिस्तवक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु यान्तराश्य बाह्यलक्ष्मीः उपैतु मा देवशतः कीर्तिश्च मणिना सह प्रादुर्भूतो अस्मि राष्ट्रेऽस्मिन् कीर्तिमद्भि ददातु मे क्षुप्तिपाशामलां ज्येष्ठां लक्ष्मीं नाश्यमाम्यहम् अभूतिं समृद्धिं च सर्वां नेणुदे मे गृहात् कंदद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रियं यशतां यश कर्दमेन प्रजाभूता
मयि संभव कर्दमं श्रियं वासनं मे कूले मातरं पद्ममालिनीम् आपसज्जन्तु सिद्धानि चिक्लितवस मे गृहे नीचदेवीं मातरं श्रियं वासनं मे कुले आद्रां पुष्पकर्णीं पुष्टिं पिङ्गला पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह आद्राय कर्णीं व्यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योस्वान् विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुह्यदाज्यमन्वः सुक्तं पंचदर्शं च श्रीकाम सततं जपेत्। ओम श्री महालक्ष्मी नमः। श्री सूक्तम् ओम हिरण्यवर्णां हरिणीं सुवर्णरजतसज्रां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानः अश्वपूर्वामृतमद्यां हस्तिनादतमोदिनीं श्रियं देवीमुपेवये सीमादेवी जुष्यतां कांसोऽस्मितां हिरण्यप्रकारा माद्राज्वलन्ती तृप्ता तर्पयन्तीं पद्मे सितां पद्मवर्णां तामिहोपवये श्रियां चन्द्रां प्रभासां दिशसा ज्वलन्तीं श्रियं लोकदेवजुष्टामुदरां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्णे नशतां तां वर्णे आदित्यवर्णे तपसो अधिजातो वनस्पतिस्तवक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु यान्तराश्य बाह्यलक्ष्मीः उपैतु मा देवशतः कीर्तिश्च मणिना सह प्रादुर्भूतो अस्मि राष्ट्रेऽस्मिन् कीर्तिमद्भि ददातु मे क्षुप्तिपाशामलां ज्येष्ठां लक्ष्मीं नाश्यमाम्यहम् अभूतिं समृद्धिं च सर्वां नेणुदे मे गृहात् कंदद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रियं यशतां यश कर्दमेन प्रजाभूता मयि संभव कर्दमं श्रियं वासनं मे कूले मातरं पद्ममालिनीम् आपसज्जन्तु सिद्धानि चिक्लितवस मे गृहे नीचदेवीं मातरं श्रियं वासनं मे कुले आद्रां पुष्पकर्णीं पुष्टिं पिङ्गला पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह आद्राय कर्णीं व्यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान् विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुह्यदाज्यमन्वः सुक्तं पंचदर्शं च श्रीकाम सततं जपेत्। ओम श्री महालक्ष्मी नमः। श्री सूक्तम् ओम हिरण्यवर्णां हरिणीं सुवर्णरजतसज्रां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानः अश्वपूर्वामृतमद्यां हस्तिनादतमोदिनीं श्रियं देवीमुपेवये सीमादेवी जुष्यतां कांसोऽस्मितां हिरण्यप्रकारा माद्राज्वलन्ती तृप्ता तर्पयन्तीं पद्मे सितां पद्मवर्णां तामिहोपवये श्रियां चन्द्रां प्रभासां दिशसा ज्वलन्तीं श्रियं लोकदेवजुष्टामुदरां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्णे नशतां तां वर्णे आदित्यवर्णे तपसो अधिजातो वनस्पतिस्तवक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु यान्तराश्य बाह्यलक्ष्मीः उपैतु मा देवशतः कीर्तिश्च मणिना सह प्रादुर्भूतो अस्मि राष्ट्रेऽस्मिन् कीर्तिमद्भि ददातु मे क्षुप्तिपाशामलां ज्येष्ठां लक्ष्मीं नाश्यमाम्यहम् अभूतिं समृद्धिं च सर्वां नेणुदे मे गृहात् कंदद्वारां दुरादर्शां
नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपवै श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रियं यशतां यश कर्दमेन प्रजाभूता मयि संभव कर्दमं श्रियं वासनं मे कूले मातरं पद्ममालिनीम् आपसिद्धन्तु सिद्धानि चिक्लितवस मे गृहे नीचदेवीं मातरं श्रियं वासनं मे कुले आर्द्रां पुष्पकर्णीं पुष्टिं पिङ्गला पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह आर्द्राय कर्णीं व्यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योस्वान विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुह्य दाज्यमन्वः सुप्तं पंचदर्शं च श्रीकाम सततं जपेत्। ओम श्री महालक्ष्मी नमः। श्री सूक्तम्। ओम हिरण्यवर्णां हरिणीं सुवर्णरजतसज्रां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानः अश्वपूर्वामृतमद्यां हस्तिनादमोदिनीं श्रियं देवीमुपेवये सीमादेवी जुष्यतां कांसोस्मितां हिरण्यप्रकारा माद्राज्वलन्ती तृप्ता तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवये श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोकदेवजुष्टामुदरां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्णे नशतां तां वर्णे आदित्यवर्णे तपसो अधिजातो वनस्पतिस्तवक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु यान्तराश्य बाह्यलक्ष्मीः उपैतु मा देवशकः कीर्तिश्च मणिना सह प्रादुर्भूतो अस्मि राष्ट्रेऽस्मिन् कीर्तिमद्भि ददातु मे क्षुप्तिपाशामलां ज्येष्ठां लक्ष्मीं नाश्यमाम्यहम् अभूतिं समृद्धिं च सर्वां नेणुदे मे गृहात् कंदद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपवै श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रियं यशतां यश कर्दमेन प्रजाभूता मयि संभव कर्दमं श्रियं वासनं मे कूले मातरं पद्ममालिनीम् आपसिद्धन्तु सिद्धानि चिक्लितवस मे गृहे नीचदेवीं मातरं श्रियं वासनं मे कुले आर्द्रां पुष्पकर्णीं पुष्टिं पिङ्गला पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह आर्द्राय कर्णीं व्यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान् विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुह्य दाज्यमन्वः सुप्तं पंचदर्शं च श्रीकाम सततं जपेत्। ओम श्री महालक्ष्मी नमः। श्री सूक्तम्। ओम हिरण्यवर्णां हरिणीं सुवर्णरजतसज्रां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानः अश्वपूर्वामृतमद्यां हस्तिनादमोदिनीं श्रियं देवीमुपेवये सीमादेवी जुष्यतां कांसोस्मितां हिरण्यप्रकारा माद्राज्वलन्ती तृप्ता तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवये श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोकदेवजुष्टामुदरां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्णे नशतां तां वर्णे आदित्यवर्णे तपसो अधिजातो वनस्पतिस्तवक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु यान्तराश्य बाह्यलक्ष्मीः उपैतु मा देवशकः कीर्तिश्च मणिना सह
प्रादुर्भूतो अस्मि राष्ट्रेऽस्मिन् कीर्तिमद्भि ददातु मे क्षुप्तिपाशामलां ज्येष्ठां लक्ष्मीं नाश्यमाम्यहम् अभूतिं समृद्धिं च सर्वां निरुदे मे गृहात् कंदद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपवै श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रियं यशतां यश कर्दमेन प्रजाभूता मयि संभव कर्दमं श्रियं वासनं मे कूले मातरं पद्ममालिनीम् आपसज्जन्तु सिद्धानि चिक्लितवस मे गृहे नीचदेवीं मातरं श्रियं वासनं मे कुले आर्द्रां पुष्पकर्णीं पुष्टिं पिङ्गला पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह आर्द्राय कर्णीं व्यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योस्वान विन्देयं पुरुषाणः यः शुचिः प्रयतो भूत्वा जुह्य दाज्यमन्वः सुप्तं पंचदर्शं च श्रीकाम सततं जपेत्। ओम श्री महालक्ष्मी नमः। श्री सूक्तम् ओम हिरण्यवर्णां हरिणीं सुवर्णरजतसज्रां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानः अश्वपूर्वां रथमद्यां हस्तिनादतमोदिनीं श्रियं देवीमुपेवये श्रीमादेवी जुष्यतां कांसोस्मितां हिरण्यप्रकारा माद्रा ज्वलन्ती तृप्ता तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवये श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदरां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्णे नशतां तां वर्णे आदित्यवर्णे तपसो अधिजातो वनस्पतिस्तवक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु यान्तराश्य बाह्यलक्ष्मीः उपैतु मा देवशकः कीर्तिश्च मणिना सह प्रादुर्भूतो अस्मि राष्ट्रेऽस्मिन् कीर्तिमद्भि ददातु मे क्षुप्तिपाशामलां ज्येष्ठां लक्ष्मीं नाश्यमाम्यहम् अभूतिं समृद्धिं च सर्वां निरुदे मे गृहात् कंदद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपवै श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रियं यशतां यश कर्दमेन प्रजाभूता मयि संभव कर्दमं श्रियं वासनं मे कूले मातरं पद्ममालिनीम् आपसज्जन्तु सिद्धानि चिक्लितवस मे गृहे नीचदेवीं मातरं श्रियं वासनं मे कुले आर्द्रां पुष्पकर्णीं पुष्टिं पिङ्गला पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह आर्द्राय कर्णीं व्यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योस्वान विन्देयं पुरुषाणः यः शुचिः प्रयतो भूत्वा जुह्य दाज्यमन्वः सुप्तं पंचदर्शं च श्रीकाम सततं जपेत्।